भव्यान् भोजति नमस्ते स्मरदर्पण नमस्ते वरगुणचिन्तामणि धीर नमस्ते ओम पूर्ण स्वर्ण गिरेन्द्र मस्तकलशन्माणिक्य भासिते पीठे पाण्डुकरामदेशपिके जन्माभिषेकोत्सवे देवेन्द्र शुभमानसैर्भित संसार संतापावृद्धेव पातु दिनेश्वरस्य भगवान् सहस्रावकीयां सभां श्रीनामयोजित शम्भवः नमे मे मनसवृतानन्त धर्मः चन्द्रार्कर्षान्तिकुन्तो सोऽसिमतिसविदिशितलोभास पूज्यः मल्लिश्रेयां स्पारिस्वोज्ज्वलजरुचिरो अभिनन्दनं पारिष्वनिमि श्रीवीरश्चेति देवान् भविददतो चतुर्विंशतिर्मङ्गलानि जिया स्वस्ति श्रीमद्राय राजगुरुमण्डलाचार्यवर्य महामधुपदीश्वररायवादी पितामह सकल विद्वजन ಚಕ್ರವರ್ತಿಗಳ ಪುಸ್ತಕ ಗಚ ಕುಂದ ಕುಂದ ನಿದೇಶಿಗಳ ಅಗ್ರಗಣ್ಯರಂ ಕುಷ್ಠಮಾಂಡಿನಿ ದೇವಿ ಲಬ್ಧವರ ಪ್ರಸನ್ನರಂ ಚಾಮುಂಡರಾಯ ಪಾದಾರ್ಚಿತಾಧ್ಯನೇಕ ಬಿರುಧಾವಳಿ ವಿರಾಜಮಾನರಂ ಬಲ್ಲಾಳರಾಯ ಜೀವರಕ್ಷಾ ಪಾಲಕರಂ ಶ್ರೀಮದ್ ಅಭಿನವ ಚಾರುಕೀರ್ತಿ ಪಂಡಿತಾಚಾರ್ಯವರ್ಯ ಸ್ವಾಮಿನಾಂ ತಪೋರಾಧ್ಯಾಭಿವೃದ್ಧಿ ನಿಮಿತ್ತಂ ಆಹಾರ ವಿಸರ್ಜ ಸಾತೃದತ್ತಾವಧಾನ ಕಂಡ ಸ್ಫಟಿತ ಜೀರ್ಣ ಜನ ಚೈತ್ಯ ಚೈತ್ಯಾರ್ಯೋದ್ಧಾರಣೈಕೋ ಧೀರರಂ ಸಮ್ಯಕ್ ವಾಜನೈಕೆ ಗುಣಗಡಾಲಂಕೃತಮಪ್ಪ ಬೆಳಗೊಳದ ಜಿನಧರ್ಮ ಕ್ಷತ್ರಿಯ ಧರ್ಮ ಮುನಿ ಆರಿಕ ಶ್ರಾವಕ ಶ್ರಾವಕರಿಗೆ ಸರ್ವ ವಿಘ್ನೋಪದ್ರವ ಶಾಂತ್ಯರ್ಥವಾಗಿ ಶ್ರೀ ಜಿನಸ್ತಿಗಂದು ಹೋದಗಮಿಂದು ಸಂದೋಹ ಪವಿತ್ರೀಕೃತೋತ್ತಮಂಗಳೆಣಿಸಿದ ನಿತ್ಯಗಟ್ಟಲೆ ಪೂಜಾ ಮಹೋತ್ಸವದಲ್ಲಿ ಪರಂ ಪೂಜ್ಯ ಆಚಾರ್ಯ ಶ್ರೀ ಸುವಿಧಿ ಸಾಗಜಿ ಮಹಾರಾಜ್ ದೇಶ तस्य चतुसंगस्य परम पूज्य दक्षिण मले आचार्य श्री वर्धमान सागर जी महाराज देश तस्य चतुसंगस्य परम समस्त मुनि आरिका क्षुल्लक क्षुल्लिका समूहस्य परम पूज्य जगद्गुरु स्वस्ति श्रीमद् अभिनव चारुकीर्ति पंडिताचार्य वर्य भट्टारक भट्टाचार्य वर्य स्वामी जीवनाम देशः सूरत निवासिनः सूरत निवासिनः श्री तन्वी जी जैन देश तस्य कुटुंब वर्गाणाम अहमदाबाद निवासिनः श्री अरुण सिंह जी जैन देश तस्य कुटुंब वर्गाणाम दीमापुर निवासिनः श्री बादल जी जैन देश तस्य कुटुंब वर्गाणाम बेंगलुरु निवासिनः श्री मालती विजय जी जैन विनय जी जैन देश तस्य कुटुंब वर्गाणाम कानून निवासिनः श्री ममता जी जैन देश तस्य कुटुंब वर्गाणाम नोएडा निवासिनः श्री चंदु विजय जैन देशः तस्य कुटुंब वर्गाणाम गुटेगांव निवासिनः श्री अशोक कुमार जी जैन देश तस्य कुटुंब वर्गाणाम समस्त दुरितव्याधि विघ्नोपद्रव ಶಾಂತ್ಯರ್ಥವಾಗಿ ಆಯುರಾರೋಗ್ಯ ಐಶ್ವರ್ಯಾಭಿವೃದ್ಧ್ಯರ್ಥವಾಗಿ ಮಾಡಿಸುವಂತ ಶ್ರೀಮದ್ ಬಾಹುಬಲಿ ತೀರ್ಥೇಶ್ವರಂಗೆ ಮಂಗಲಾಭಿಷೇಕ ಪೂಜೋತ್ಸವ ಏನೋದ್ರುತಂ ಭವ್ಯ ಜಗದ್ಭವ ಧೃತಂ ಏನ ದುರಂತಮೇನ ಪೂರ್ಣಾತಮರ್ಹಂತಮಿಹಾಭಿಷೇಕ್ತಂ ಸಂಪೂರ್ಣ ಕುಂಭಂ ವೈಮುದ್ಧರಾಮಃ अज्ञानादिमहत्वनिर्जितमः त्वाकाशमित्यम्भजां व्याजासिन्मभिसिञ्चतीह महतां परिश्रुताशङ्ककै आचाचैरपि शीतलैः सुमधुरैः तीर्थोपनीतैर्जरैः शान्त्यापादितवारिमूर्तिमनघं देवं जिनं स्नापये। ॐ ह्रीं श्रीं क्लीं ऐं रं श्रीमद्बाहुबली परमजनदेवाय पवित्रत्र जलाभिषेकं करोमि स्वाहा। शेषटोत्तरे कलशा प्रभु जी के शिर चरणों में, शेषटोत्तरे कलशा प्रभु जी के चरणों में। ॐ ह्रीं श्रीं क्लीं ऐं रं हं मं हं सं दं दं मं मं हं हं सं सं दं दं पं पं झं झं झीं झीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्रावि द्रावि ॐ नमस्ते भगवते श्रीमते पवित्रत्र जलाभिषेकं करोमि स्वाहा। वाकाशमित्यं भजां याजासिन्मभिसिञ्चतीह महतां परिश्रुताशङ्ककै आचाचेतरपि शीतलैर्सुमधुरैः तीर्थोपनीतैर्जलैः शान्त्यापादितवारिमूर्तिमनघं देवं जिनं स्नापये। ॐ ह्रीं श्रीं क्लीं ऐं रं श्रीमद्बाहुबली परमजनदेवाय। पवित्रत्र जलाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं मरं मं हं सं दं बं मं मं हं हं सं सं दं दं पं पं जं जं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य। ॐ नमो ते भगवते श्रीमते पवित्रत्र जलाभिषेकं करोमि स्वाहा। सदृशं देवस्य सेवा कृते मत्वेति स्वमेत्यतां स्नपयति क्षीरम्बुरासि ध्रुवं मित्रदुभावितशङ्ककैर्बहुसुभैः क्षीरेतजलं स्नापयेत् क्षीराभासृतरं सुमेरुशिखरे क्षीराभिषेकाप्तये। ॐ ह्रीं श्रीं क्लीं ऐं मरं वं मं हं सं दं बं मं मं हं हं सं सं दं दं पं पं झं झं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य। ॐ नमस्ते भगवते श्रीमते पवित्रतर क्षीराभिषेकं करोमि स्वाहा। कृष्णगुरुसल्लमङ्गनि साक्षतामवदोल्यचूर्णै शालेयचूर्णै हरिचन्दनार्तरु दत्वर्तये स्नेहहरेजिनाङ्गं काश्मीर कृष्ण गुरुसल्लवङ्ग निशाक्षतामवबभुवचूर्णै शालेयचूर्णै हरिचन्दनार्तरु दत्वर्तये स्नेहहरेजिनाङ्गम्। ॐ ह्रीं श्रीं क्लीं ऐं मरं वं मं हं सं दं बं मं मं हं हं सं सं दं दं पं पं झं झं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य। ॐ नमस्ते भगवते श्रीमते पवित्रतर हरितचूर्णाभिषेकं करोमि स्वाहा। निर्मल सुगंध अक्षत पुष्पचरूजे मन अभिराय दीप धूप फल अर्घ्य सुलेकर नासिर ताल मृदंग बजा श्री बाहुबली जी के चरण कमल पर बेरी बेरी जाओ भाई मन बचुकाय। ओ करुणानिधि भव दुख मेटो याति में पूजो प्रभु पाय। ॐ ह्रीं श्रीं क्लीं ऐं श्रीमद् बाहुबली परमदेवाय अनार्यपद प्राप्ताधिवर्गं निर्वपामि स्वाहा। शुद्ध परिहार शुद्ध कर्पूर सम्य दितचन्दनेन जिनेन्द्र देवासुर पूजितस्य विलेपनं चारु करोमि भक्त्या। ॐ ह्रीं श्रीं क्लीं ऐं मरं वं मं हं सं दं बं वं मं हं हं सं सं दं दं पं पं झं झं जीं जीं क्षीं क्षीं द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य। ॐ नमस्ते भगवते श्रीमते पवित्रतर चंद हरिहस्तगन्धाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं ह्रीं श्रीमद् बाहुबली परमजनदेवाय अनार्घ्यप्रदाप्ताधिवर्गं निर्वपामि स्वाहा। पवित्रत्र ॐ अमृते अमृतोद्भवे अमृतवर्षिणि अमृतं श्रामिणि श्रामिणि सं सं क्लीं क्लीं लों लों द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य श्रीमद् बाहुबली परमजनदेवाय छत्रत्रे स्थापनं करोमि स्वाहा। दिव्यध्वनिश्चामरभासनं च भामण्डलं दुन्दुविरादिपत्रं सत्रातिहार्याणि जिनेश्वराणां कुलकुलारमल्ली कुमुदकुरवकोद्यद्योतिका केतकीनां मरुवकदमनानां मालती चम्पकानां जिनचरणपुरस्ता अञ्जलिं प्रोक्षपामः। ॐ ह्रीं श्रीं क्लीं ऐं ह्रीं श्रीमद् बाहुबली परमजनदेवाय अनर्घ्यपदप्राप्ताधिवर्गं निर्वपामि स्वाहा। ॐ नमः सिद्धेभ्यः ॐ नमः सिद्धेभ्यः ॐ नमः सिद्धेभ्यः श्रीगण्डोद्भवकर्दमे सृजरे कर्पूर्णचूर्णैर्मितैः सम्मिश्रैरतिगन्धविवर्धननदिकासर्गोपाधिभिः। पातोऽपि परिपूर्तेन कर्षयन्नन्तस्थितं नात्मनं शान्त्यर्थं महाशान्तिमन्त्रप्रणेर्देवं चिरं स्नापेत्। ॐ ह्रीं श्रीं क्लीं ऐं रहं मं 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 सं तं पं मं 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 सं सं तं तं पं पं जं जं जिं जिं क्षिं क्षिं द्रां द्रां द्रीं द्रीं द्राव्य द्राव्य। ॐ अं क्रों ह्रीं परम समस्त परम पूज्य आचार्य श्री सुविधि सागर जी महाराज देश तस्य चतुसंगस्य परम पूज्य आचार्य श्री वर्धमान सागर जी महाराज देश तस्य चतुसंगस्य समस्त मुनि आरिका क्षुलक समूहस्य परम पूज्य जगत गुरु स्वस्ति श्रीमद् अभिनव चारुकीर्ति पंडिताचार्य भट्टारक भट्टाचार्य स्वामी जी नाम देश MP निवासना श्री पुष्पेंद्र कुमार जी जैन नाम देश तस्य कुटुंब वर्गाणां जिनेन्द्र धर्मेंद्र जी जैन नाम देश अतिशय कुमार जी जैन नाम देश ओम ह्रीं देवर्ष प्रतीक अंकिता रेखा पाटोजी नाम देश तस्य कुटुंब वर्गाणां इंदु निवासना श्री अक्षय सानिल जी जैन नाम देश जयकुमार जी जैन नाम देश अंतिम निधि काबरीवाल जी जैन नाम देश तस्य कासलीवालो नाम देश तस्य कुटुंब वर्गाणां सर्वेषां सर्वभाविजनानां श्रीरस्तु तथास्तु सिद्धिरस्तु वृद्धिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु। ओम निखिल भवन मंगली भूत जनपति समन समय संप्राप्ताः वरमाभि नमः कर्पूर कालाकर कुंकुम हरिचंदन दिनेक सुगंधि बंधुर गंध द्रव्य संबंध संभार स्वरूपातिशया समाकृष्ट समज कपूर तरबिगलित मधु तमधु करुणिकर अर्हत परमेश्वर पवित्र तरगात्र स्पर्शन मात्र भूत भगवदिदं गंधोदकदारामष्टमशीशमर निबंधनं शांतिं करोतु तथास्तु कांतिमाविष्ट करोतु तथास्तु कल्याण प्राद करोतु तथास्तु सौभाग्यं संतनोतु तथास्तु आरोग्यं मातनोतु तथास्तु संपदं संपादयतु तथास्तु विपदं अवसादयतु तथास्तु आयुर्द्रागयतु तथास्तु श्रियं श्लाघयतु तथास्तु शुद्धिं विशुद्धयतु तथास्तु बुद्धिं विवर्धयतु तथास्तु श्रेय पुष्णातु तथास्तु प्रतिमायमुष्णातु तथास्तु अनाभिमतं निवारयतु मनोरथं परिपूरयतु परमसर्वकारणमिदं परममङ्गलमिदं परम पावनमिदं स्वस्ति स्तुते स्वस्ति स्तु मे हम जं जीं शिवं स स्वाहा। ओम नमो अर्हते भगवते श्रीमते श्रीमद् बाहुबली परमदेवाय सिद्धाय बुद्धाय त्रिलोकशंकराय सत्यज्ञानाय सत्यब्रह्मणे घाति कर्मक्षयंकराय अजराय अमराय अभवाय परम पूज्य आचार्य श्री सुविधि सागर जी महाराज नाम देश तस्य चतुसंगस्य परम पूज्य आचार्य श्री वर्धमान सागर जी महाराज नाम देश तस्य चतुसंगस्य समस्त मुनि आरिका क्षुलक क्षुलिका समूहस्य परम पूज्य जगत गुरु स्वस्ति श्रीमद् अभिनव चारुकीर्ति पंडिताचार्य स्वामी जी नाम देश MP निवासना श्री पुष्पेंद्र कुमार जी जैन नाम देश चार नाम देश तस्य कुटुंब वर्गाणां जिनेन्द्र नाम देश धर्मेंद्र जी जन्म नाम देश अतिशय कुमार जी जन्म नाम देश तस्य कुटुंब वर्गाणां हैदराबाद निवासना श्री देवर्ष प्रतीक अंकिता रेखा पाटोदी नाम देश तस्य कुटुंब वर्गाणां इंदु निवासना श्री अक्षय सानिल जी जन्म नाम देश जयकुमार नाम देश अंतिम निधि नाम देश ओम ह्रीं अंतिम निधि कास्तिवाल नाम देश तस्य कुटुंब वर्गाणां सर्वेषां सर्वभाविजनानां अपमृत्युं चिंत चिंत बिंद बिंद सर्व पाप प्रणाशनाय सर्व विघ्न विनाशनाय सर्व रोगोपसर्ग विनाशनाय सर्व परकृत क्षुद्रोपद्रव विनाशनाय सर्व क्षामधामर विनाशनाय ओम भ्रां भ्रीं ह्रूं ब्रवं ब्रह अस्यावस परम पूज्य आचार्य श्री सुविधि सागर जी महाराज देश तस्य चतुसंगस्य परम पूज्य आचार्य श्री वर्धमान सागर जी महाराज देश तस्य चतुसंगस्य समस्त मुनि आरिका क्षुलक क्षुलिका समूहस्य परम पूज्य जगद्गुरु स्वस्ति श्रीमद् अभिनव चारुकीर्ति पंडिताचार्य स्वामी जी नाम देश MP निवासना श्री पुष्पेंद्र कुमार जी जन्म नाम देश तस्य कुटुंब वर्गाणाः श्री जिनेन्द्र धर्मेंद्र जी जन्म नाम देश अतिश कुमार जी जन्म नाम देश तस्य कुटुंब वर्गाणां हैदराबाद निवासना श्री देवर्ष जी जन्म नाम देश प्रतीक नाम देश अंकिता नाम देश रेखा नाम देश ऋषा नाम देश ऋषा पाटोदी नाम देश तस्य कुटुंब वर्गाणां इंदु निवासना श्री अक्षय सुनील जी जन्म नाम देश जयकुमार जी जन्म नाम देश। अंतिम जिजेन नाम देश निमी नाम देश कास नाम देश तस्य कुटुंब वर्गाणां दास कुटुंब वर्गाणां सर्व शांतिं कुरु कुरु तुष्टिं कुरु कुरु पुष्टिं कुरु कुरु आयुरारोग्य ऐश्वर्याभिवृद्धिं कुरु कुरु आदित्यादि नवग्रह दोष शांतिं कुरु कुरु सर्व दोष शांतिं कुरु कुरु नमः स्वाहा। संपूजकानां प्रतिपालकानां ऐतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञां करोतु शांतिं भगवान जिनेन्द्र। चंदन तंडुल पुष्पकै चरुसदीप सुधूप फलार्घ्यकै नवल मंगल गानर्वाङ्कुलै जिन गृहे जिननाथमहं यजे। ओम ह्रीं श्रीं क्लीं ऐं मरं श्रीमद् बाहुबली परमजनदेवाय महाशांति मंत्र पठनेभ्यो अनर्घ्यप्रद प्राप्तादिवर्गं निर्वपामि स्वाहा। विधि मंगल आरती कीजे पंच परम पद भज सुख लीजे। पहली आरती श्री जिन राजा भवदधि पार उतार जिया। दूसरी आरती सिद्धन केरी सुमरन करत मिटे भव पेरी। तीसरी आरती सूर मुनिंदा जन्म मरण दुख दूर करिंदा। चौथी आरती श्री उपजाया दर्शन देखत पाप पलाय। पांचमी आरती साधु तिहारी कुमति विनाशन शिव अधिकारी। छठी 11 प्रतिमाधारी श्रावक बंधु आनंदकारी। सातमी आरती श्री जिनवाणी ध्यानत स्वर्ग मुक्ति सुखधामी। आठवीं आरती करे तपस्या होय मोक्षगामी। जो कोई आरती करे करावे सुर नर नारी अमर पद पावे।